జయలక్ష్మి గారు జై సీతారాం చెప్పండి అమ్మా. ఓం నమో భగవతే వాసుదేవాయ. శ్రీమన్నారాయణీయం. నేను 25వ దశకం కంఠస్థం చేశాను. నేను అస్మిన్ పరాత్మన్ 4.0లో నేర్చుకుంటున్నాను. ఇప్పుడు చెప్తాను. 25వ దశకము నరసింహావతార వర్ణనము 1వ రాగం. स्तम्भे गट्ठयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवाभूद्रवः श्रुत्वायम् किल दैत्यराजहृदये पूर्वम् कदाप्यश्रुतम् कम्पः कश्चन सम्पपात चलितोऽप्यम् भोजभूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषि महासंरम्भिणी स्तम्भतः सम्भूतम् न मृगात्मकम् न मनुजाकारम् वपुस्ते विभो किम् किम् भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फूर्जद्दवलोग्ररोम विकसद्वर्ष्मा समादृम्बधाः तप्तस्वर्ण सवर्ण घूर्णदतिरूक्षाक्षम् सटाकेसर प्रोत्कम्प प्रणिकुम्बिताम्बरमहो जीयात्तवेदम् वपुः व्याप्तव्याप्तमहादरी सखमुखम् खड्गोग्रवल्गन्महाजिह्वा निर्गमदृश्यमानसुमहादंश्रायुगोर्दामरम् उत्सर्पद्वलिभङ्गभीषणहनुम् ह्रस्वस्थवीयस्तरग्रीवम् पीवरदोषतोद्गनक क्रूराम् सुदूरोल्बणम् व्योमोल्लङ्घि घनाघनोपमघन प्रध्वान निर्धावित स्पर्धालुप्रकरम् नमामि भवतः तन्नारसिंहम् वपुः नूनम् विष्णुरयम् निहन्यमुमिति भ्राम्यद्गदाभीषणम् दैत्येन्द्रम् समुपाद्रवन्तमध्याः दोर्भ्याम् मृदुभ्याममुम् वीरो निर्गलितोऽध खड्गपलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोद्यतम् त्वामहो भ्राम्यन्तम् दितिजाधमम् पुनरपि प्रोद्गृह्य दोर्भ्याम् जवात् द्वारे धोरुयुगे निपात्य नखरान् व्युत्थाय वक्षो भुवि निर्भिन्दन्नदिगर्भनिर्भरगलद्रक्ताम्बुबद्धोत्सवम् पायम् पायमुदैरयो बहुजगः संहारि सिंहारवान् त्यक्त्वा तम् हतमाशु रक्तलहरी सिक्तोन्नमद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीम् चाखाद्यमाने त्वयि भ्राम्यद्भूमिविकम्पिताम्बुधिकुलम् व्यालोलशैलोत्करम् प्रोसर्पत्खचरम् चराचरमहो दुःस्थामवस्थाम् ददौ तावन्मांसवपाकरालवपुषम् घोरान्त्रमालाधरम् त्वाम् मध्ये सभमिद्धरोषमुषितम् दुर्वारगुर्वारवम् अभ्येतुम् न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वे शर्वविरिञ्च वासवमुखाः प्रत्येकमस्तोषत भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः शान्तस्त्वम् करमस्य मूर्ध्नि समधाः स्तोत्रैरथोद्घायतः तस्या कामधियोऽपि ते निथवरम्
लोकाय चानुग्रहम् एवं नाटितरौद्रचेश्रितविभो श्रीतापनीयाभिदश्रुत्यन्तस्फुटगीत सर्वमहिमन् अत्यन्तशुद्धाकृते तत्तादृङ् निखिलोत्तरम् पुनरहो कस्त्वाम् परोल्लङ्घयेत् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नृसिंहम् भीषणम् भद्रम् मृत्युर्मृत्युम् नमाम्यहम् श्रीकृष्णाय परब्रह्मणे नमः नारायण अखिल गुरो भगवन् नमस्ते వెరీ నైస్ అమ్మా, కంగ్రాచులేషన్స్. చాలా చాలా బాగా చెప్పారు. మేము మిమ్మల్ని ఇన్స్పిరేషన్ గా తీసుకోవాలమ్మా. మేము ఇంత చిన్నవాళ్ళమైనా మేము చెప్పలేము, మీరు ఇంత బాగా చక్కగా చెప్పారు. స్వామి దయ మీకు ఎల్లప్పుడూ ఇలాగే ఉండాలని, సంతోషంగా ఉండాలని కోరుకుంటున్నానమ్మా. వెరీ నైస్. థ్యాంక్స్ మేడం. జయలక్ష్మి గారు కంగ్రాచులేషన్. చాలా బాగా చెప్పారండి. చాలా బాగా చెప్పారండి జయలక్ష్మి గారు. కంగ్రాచులేషన్స్. చాలా బాగా చెప్పారు. ఎంత బాగా చెప్పారు. స్పష్టంగా. జయలక్ష్మి గారు చాలా బాగా చెప్పారండి. చాలా కూల్ గా చెప్పారు, టెన్షనే లేకుండా. చాలా బాగుంది. జయలక్ష్మి గారు చాలా చాలా బాగా చెప్పారండి. కంగ్రాచులేషన్స్ అండి. థ్యాంక్ యూ అమ్మా. థ్యాంక్ యూ. చాలా బాగా చెప్పారండి మీరు. థ్యాంక్ యూ అమ్మా. థ్యాంక్ యూ. చాలా బాగా చెప్పారు.